श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् पञ्चदशाधिकशततमः सर्गः। भरतः स्वमातृर् अयोध्यां प्रवेश्य वसिष्ठानुमतः शत्रुघ्नादिभिः सह नन्दिग्रामं प्राप्तः पादुकायुगुलं राज्ये अभिषिच्य स्वयं मुनिवेषधारी तदुपरि छत्रं बिभ्राणे राष्ट्रं प्रशशास। तदो निक्षिप्य मातृस्ता अयोध्यायां दृढव्रतः भरतः शोकसन्तप्तो गुरुनिदमथा ब्रवीत्, नन्दिग्रामं गमिष्यामि सर्वानामन्त्रयेत्र वः, तत्र दुःखमिदं सर्वं सहिष्ये राघवं विना। गतश्चाहो दिवं राजा वनस्थः स गुरुर्मम, रामं प्रतीक्षे राजाय स हि राजा महायशाः। एतत् श्रुत्वा शुभं वाक्यं भरतस्य महात्मनः, अब्रुवन् मन्त्रिणः सर्वे वसिष्ठश्च पुरोहितः। सुभृशं श्लाघनीयं च यदुक्तं भरतत्वया, वचनं भ्रातृवात्मा वात्सल्याम् यदनुरूपं तत्तवैव यतत्। नित्यं ते बन्धुलुब्धस्य तिष्ठतो भ्रातृसौहृदे, मार्गमार्यं प्रपन्नस्य नानुमन्येत कः पुमान्। मन्त्रिणां वचनं श्रुत्वा यथाभिलषितं प्रियम् अब्रवीत् सारथिं वाक्यं, रतो मे युज्यतामिति। प्रहृष्टवदनः सर्वा मातृः समभिभाष्य च, आरुरोह रथं श्रीमान् शत्रुघ्नेन समन्वितः। आरुह्य तु रथं क्षिप्रं शत्रुघ्नभरतावुभौ, ययतु परमप्रीतौ वृत्तौ मन्त्रिपुरोहितौ। अग्रतो गुरवः सर्वे वसिष्ठप्रमुखा द्विजाः, प्रययुः प्राङ्मुखाः सर्वे नन्दिग्रामो यतो भवेत्। फलं च तदनाहूतं राजाश्वरतः सङ्कुलं, प्रययौ भरते याते सर्वे च पुरवासिनः। रतस्थ स तु धर्मात्मा भरतो भ्रातृवत्सलः, नन्दिग्रामं ययौ तूर्णं शिरस्यादाय पादुके। भरतस्तु ततः क्षिप्रं नन्दिग्रामं गान्धिग्रामं प्रविश्य सः अवतीर्य यथा तूर्णं गुरुनिदमभाषत। एतद्राज्यं मम भ्रात्रा दत्तं संयासमुत्तमं, योगक्षेमवहे क्षेमे पादुके हेमभूषिते। भरतः शिरसा कृत्वा संन्यासं पादुके ततः, अब्रवीद्दुःखसन्तप्तः सर्वं प्रकृतिमण्डलं। छत्रं धारयत क्षिप्रम् आर्यपादविमौ सतमतौ, आभ्यां राज्ये स्थितो धर्मः पादुकाभ्यां गुरोर्मम। भ्रात्रा तु मयि संन्यासो निक्षिप्तसौहृदादयम्, तमिमं पालयिष्यामि राघवागमनं प्रति। क्षिप्रं संयोजयित्वा तु राघवस्य पुनः स्वयं, चरणौ तौ तु रामस्य द्रक्ष्यामि सह पादुकौ। ततो निक्षिप्तभागोऽहं राघवेन समागतः, निवेद्य गुरवे राज्यं भजिष्ये गुरुवर्तिताम्। राघवाय च संन्यासं दत्त्वे मे वरपादुके, राज्यं चेदमयोध्यां च दूतपापो भवात्यहेम भवात्यह भवाम्यहम्। अभिषिक्ते तु काकुस्ते प्रहृष्टमुदिते जने, प्रीतिर्मम यशश्चैव भवेत् राज्याच्च दुर्गुणम्। एवं तु विलपन्दीनो भरतः स महायशाः, नन्दिग्रामे अकरोत् राज्यं दुःखितो मन्त्रिभिः सह। सकल्व
सवल्कलजटाधारी मुनिवेशधर प्रभुः नन्दिग्रामे वसत् धीरः ससैन्यो भरतस्तदा रामागमनमाकाङ्क्षन् भरतो भ्रातृवत्सलः भ्रातुर्वचनकारी च प्रतिज्ञापारगस्तता पादुके स्वभिषिच्छात नन्दिग्रामे वसत्तदा सवालव्यजनं छद्रं धारयामास स्वयं भरतशासनं सर्वं पादुकाभ्यां निवेदयन् ततस्तु भरत श्रीमान् अभिषिच्यार्य पादुके तदधीनस्तदा राज्यं कारयामास सर्वदा तदा हि यत्कार्यमुपैति किञ्चिदुपायनं चोपहृतं महार्हम् सपादुकाभ्यां प्रथमं निवेद्य चकार पश्चात् भरतो यथावत् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे पञ्चदशाधिकशततमः सर्गः।